हरि ओम। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् कुरु कुरुत्र गंगा प्रवासे पुष्करणे एतानि पुण्यतीर्थानि पूजाकाले भवन्तु। ओम विष्णुर्विष्णुर्विष्णुः अद्य पुण्यानि वैशाखशुक्लतृतीया चाख्याय पुण्यदतिथौ भृगुपते भृगुबारे जयन्त्युत्सवमागते रोहिणी वृषराशौ श्री चन्द्रमस्यर्कमेषगे लक्ष्मीनारायणाग्र्यमभिषेकं करोमि च श्रीनर्मदेशमहं चात्र कनकेशाभिषेचनं श्रीगोदावर्यमृताभि विश्वकल्याणहेतुना श्रीकृष्ण माधव विष्णुर्गोपाल केशवस्तथा गोपीनाथ हरे राम बालाजी श्रीबुद्धेश्वर श्रीगणेश हनुमान श्री गायत्री पावनी मम गंगे दुर्गे कनके च भारती जानकी देवी श्री राधे सर्वदेवश्च समागत्य जपूद्यने ददत्वाशीषमलभ्या क्षयं च दुःखिनं कृते सप्तमुखीय नृसिंहो लक्ष्म्या श्रीवल्लभश्च मे समागत्य कृपाशिर्मे वर्षतु कनकाशिषं सर्वजनहितायैव सर्वजनसुखाय च सविनयेन याचयं वराख्याय माधुचते नर्मदा श्रीबुधेषु मे गोदावरी स्वरूपिण पुण्याप्लुतजलपृष्ट्या चासुतोषेण तोषितं कनकाख्ययशशिश्च क्षुधार्तादिदथा प्रभो चिराय ख्यायमस्तु श्री सम्मन्नास्तु धरणी सम्पन्नास्तु धरणी विश्वजनसुखायैव भारतकलसहितं राष्ट्रोऽयं राजतां नित्यं विश्वशक्तिस्वरूपिणा। हरि ओम्। अथ ऋग्वेद प्रथममण्डलः सूक्तं सप्तम। इन्द्रमिद्गाथिनो बृहदिन्द्रमर्के वीरर्किणः इन्द्रं वाणीरनुशत इन्द्र ईधार्यो स च सम्मिश्ल आवचोजुज इन्द्रो वज्रीहिरण्यया इन्द्रो दीर्घाय चक्षस आशुर्यं रोहयद्दिवि विगो वीरद्रिमैरय। इन्द्रपादेषु न वा सहस्रप्रधानेषु च उग्र उग्रविरुतिभिः इन्द्रं वयं महाधन इन्द्रमार्भे हवामहे युजं वृत्रेषु वज्रिणं मासानु बृसन्नामुञ्चरुं सत्रादावन्नापावृद्धि अस्मभ्यमाप्रतिस्कुत तुञ्जे तुञ्जे य उतरे स्तोमा इन्द्रस्य वज्रिणा। न विन्धे अस्य सुष्टुतिं वृषायुथेव वंशकः पृष्टिरीयत्योजस ईशानो अप्रतिस्फुता। य एकश्चस्रणीनां वसूनामीराजति इन्द्रः पञ्चक्षितीनाम् इन्द्रं वो विश्वतस्परि हवामहे जनेव अस्माकमस्तु केवलः। अथो हरि ओम्। अथ चतुर्वेदः प्रथमोऽध्यायः मन्त्र 25तः 28 यावत्। पृथिवी देवजन्योषध्यास्ते मूलं माहिगुंसीशां प्रयङ्गच गोष्ठानं वर्षतु ते द्युर्वधानदेव सविता परमस्य पृथिव्यां गुंसतेन पाशीर्यस्मान् वेष्टियं च वयं द्विस्मास्तामातो मामो अपारारुं पृथिवीव्यै देवयजनाद्वध्यासं व्रजं गच्छ गोष्ठानं वर्षतु ते द्युर्वधान देव सविता परमस्य पृथिव्या गुंसतेन पाशैर्योऽस्मान्वेष्टि यं च वयं द्विस्मास्तामतो मामुक् अररोदिवं मापात्पौ द्रप्सास्ते द्यङ्मास्कान् व्रजं गच्छ गोष्ठानं वर्षतु ते द्युर्वधान देवशिवसे सविता परमस्यं पृथिव्याङ्गुं। स तेन पाशैर्योऽस्मन्वेष्टि यं च वयं द्विष्मास्तामतो मामुक् गायत्रेण त्वा छन्दसा परिगृह्णामि तैष्टुभेन त्वा छन्दसा परिगृह्णामि जागतेन त्वा छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चासि स्योना चासि सुसदा चास्यूर्जस्वती चासि तपयस्वती च पुरक्रूरस्य विसृप वीरप्सीनुदादाय पृथिवीं जीवदानुम यामेरयंश्चन्द्रमशेष्वधाभिस्तामु धीरासु अनुदिश्य यजन्ते प्रोक्षणीरासादाय द्विशतो वधूषि। हरि ओम्। अथ सामवेदो सामवेदः पूर्वार्चिका आग्नेयपर्व सप्तमकाण्डः। आजुहोता हविषा मर्दयध्वं निहोतारं गृहपतिं दधिध्वं ईडस्पदे मनसा रात हव्यागुंसपर्यता यजतं पस्त्यानां चित्र इच्छिषु स्तरुणस्य वख्यधूनयो मातरावन्मेति धातवे अनुधा अजजीजनदधा चिदाववख्यसद्यो मही दूत्यां च दूत्यां चरन् इदं च एकं परहूत एकं तृतीयेन ज्योतिषा संविशस्व संवेशनास्तन्मे चारुरेधि प्रियो देवानं परमे जनित्री इमगुं स्तोममर्हति जातवेदसे रथमिव संमाहे मम मनीषया। भद्रायीर्णः प्रमतिरस्य सगुंसाद्यग्नि सखीमारीषामावयं तव मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुं सम्भ्राजमतिथि जनानामासन्नपात्रं जनयन्त देवाः। हरि ओम्। वित्वदापो न पर्वतस्य पृष्ठादुक्थेभिरग्ने जनयन्त देवाः तं त्वा गिरसुष्टुतयो वाजयन्त्याजिन गीर्वाहुजिज्ञुरश्वा आवो राजानमध्वरस्य रुद्रगुंभूता गुं सत्ययजगुं रोजस्युः अग्निं पुरातनयित्नुरचिताधिरण्यरूपमवस्य कृणोध्वम् इन्धे राजसमर्जो नमोभिर्जस्य प्रतीकमाहुतं ध्रुधृतेन नरोहव्येभिरीडते सबाध अग्निरग्रमुष क्षामशोचि प्रकेतुना बृहता। हरि ओम्। प्रकेतुना बृहता यत्यग्निरारोदसी वृषभोरोरवीति जीवसिदन्तादुपमामोदानडपामुपस्थे महिषा भवर्ध अग्निं नरोदिधिभिररण्युर्हस्ताच्युतं जनयत प्रशस्तं दूरे दृशं गृहपतिमाताभ्यो। अथर्ववेद प्रथमखण्डसूक्तं सप्तमम्। स्तुवानमग्न आवाहयातु दानं किमीदिनं त्वं हि देव वन्दितो हन्तादस्युर्बभूवित आज्यस्य परमेष्टिं जातवेदस्तनूवसिन् अग्ने तौलस्य प्राशानयातु दानं विलापय विलापन्तु यातु दाना अत्रेनो ये किमीदिन अथेदमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निपूर्वा आरभतं तेन्द्रो नुदतु बहुमान् ब्रवीतु सर्वो यातु मान् अयमस्मि चेत्य पश्यां ते वीर्यं जातवेद प्रणो ब्रूहि यातु दानं रुचक्षा त्वया सर्वे परितप्ताः पुरस्तत आयन्तु प्रब्रुवाणा उपेदम्। हरि ओम्। आरभस्व जातवेदो अस्माकार्थाय जगीषे हितो नो अग्ने भूत यातु दानं विलापय त्वामग्ने यातु दानानुपाबधं यहावः अर्थेशामिन्द्रो वज्रेणापि शीर्षानि वृष्टतु। अथो संयोग्योपनिषदि तन्तिपाठः। ॐ आप्यायन्तो ममाङ्गानि वाक्प्राणश्चक्षु श्रोत्रमतो बलामिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं मा ब्रह्म निराकुर्यं मा ब्रह्म निराकरोद निराकरणमस्त्व निराकरणं मे अस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्ति। हरि ओम्। हिममपि स्वराशिर्मे कामनास्तु च पूरिता पराशरीय गोत्रीय हर्षदरीतिकांसतो लक्ष्मीनारायण रूपी बालाजी बाला बालजातश्च भवतु राकेश दुहितोश्चापि। परिच्युतिर्नमस्तु वै। गोपालनन्दकिशोरो मुकेशोन्निति मे अति मे प्रिया परशुराम श्री कृष्णाङ्कितमारुति दुष्यन्तानिलसन्तोषः कुन्दनात्मनि सततं जनधानसुखासरवं राजतां राजतां भुवि। हरि ओम। जगन्नाथ सरस्वत्या वृन्दावने च सन्तिजः प्रफुल्लपूर्णिमायुक्तो गायत्री प्रतिपात्मकः ऋषिकेशश्च सुरमाया विप्रचूनुस्वनेन च रजनीश सुमित्रिषु सौभागी च प्रसन्नता ज्योत्याशोकेन रञ्जन्ते प्रसन्तमतयचिरा प्रतापेन विलासिन्या संयोगन्तो रमापतिः पद्मलोचनमीनस्या पतञ्जलिकविशता वेदवती सरजीषु विभुचिन्ताचितात्ममीरया मधुमाभार्य पुरुषस्य उत्तमास्ति मधुगिरा नर्मदालोचना कन्ति सुशीला शान्ति सारळा सरोजिन्यानसूयमे शैलेन्दुरेणु सविता सुमित्रा गिरिजा माता लक्ष्मी सरस्वती प्रिया जूनु मातृस्वसा सर्वे सुभद्रा भद्ररूपिणः मीरा भक्त्याश्रितेनैव श्रीकृष्णेश्वरपूजकः पूजयामि चरणेषु गीतापुष्पसमञ्जुलम्। हरि ओम्। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलावरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीला मङ्गल्यदासु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारि प्रेमत्रपा प्रणीतानि गतगतानि मालादृशोर्मधुकरीव महोन्मले दामे श्रीं सुसागरसम्भवाय विश्वामरेन्द्रपदवे ब्रह्मदानदस्य आनन्दहेतुरधिकं मुरवीशिषोऽपि ईशानिधियतु महीक्षणमीक्षणामिन्देवरोदरसोदरमिन्दिराय आनीलताख्यमधिगम्य मुदा मुकुन्द आनन्दकं नमनिमेषमनन्दतन्त्रम् आकेकराश्रितकनीनिकपद्मनेत्रं भूतिर्भवेन्मम भुजङ्गशयङ्गनाय भावन्तरे मधुजितसितकौस्तुभेय हारावदेव हरिनीलमयी विभात कामप्रदा भगवतोऽपि कटह्यमाल कल्याणमावहतु मे कमलालयाय कालाम्बुलाललितोरसिकैठवाय धाराधरे स्फुरतिजातडिजङ्गने पातु समदर्तमानि गर्भद्राणि भार्गवनन्दन प्राप्तं पदं प्रथमतः किल यत्प्रभावं माङ्गल्यभाजमुजुमादिनि मन्मनेन नारायण प्रणयन गोवा दृष्ट्या दृष्टि प्रहर्ष पुष्टि कृषि मम पुष्कर विष्णुराय गिर्जे भदेशि गरुड सुंदरी साकं शेखर वल्लभे सृष्टि स्थिति प्रलय संस्थाय तसे नमस्ते भुवने गुरु तरुणे श्रुतिनं शुभकर्म फला प्रसूति रत्नं गणान्नवाय सत्यं सद्वनिकेतनाय पुष्टिनं पुरुषं वलवाय नमस्तु नालिंगनिवारणाय नमस्तु दुग्धमूर्ति नमस्तु सोमाप्रसोदराय नमस्तु नारायण वल्लभाय संपर्क संप्रदान स्वरूपाय की। प्रातर्नमामि जगतं जननीमशेष लोकाजनाद कमळे कमळाचे वल्लभे करुणा पुरतरमिरम् अवलोकमान किंचनान सुबंती त्रैमी त्रैमी जीवनरमा रुद्र भाग्य भाग्य भवन्ति सुवर्णधर इति श्रीमत्सम्प्रदाय ओम उग्रमिरमहरभातामगुरुसिंहविषमगुरुमुद्रमामि सप्तमी गुरुसिंहेन सप्तमुख्य महालक्ष्मीमस्तुते। ओम त्रयंबक जलामि सुग्नि सुवर्णं प्रभारोपणे मुद्रमतमां नमो नमः गुरुसराय नमो नमः। ओम नमो नमः गुजावरिष्ठाय नमो नमः। ओम नमो नर्मदा त्रयंबकेश्वराय नमो नमः। ओम नमो नमः महाकालेश्वराय नमो नमः। ओम नमो नर्मदा ओंकारेश्वराय नमो नमः। ओम नमो रामेश्वराय नमो नमः। ओम नमो नमः बद्रीनाथाय नमो नमः। ओम नमः सिंहशंकराय नमो नमः। ओम नमो नर्मदा ओम नमो नर्मदा नागेश्वराय नमो नमो नर्मदा सुमनाथेश्वराय नमो नमः। ओम नमो नर्मदा विश्वनाथाय नमो नमः। ओम नमो नर्मदा कृष्णेश्वराय नमो नमः। ओम नमो नर्मदा सापीश्वराय नमो नमः। ओम नमो नर्मदा लोकनाथ नमो नमः। ओम नमो नर्मदा लिंगराज नमो नमः। ओम नमो नर्मदा विश्वेश्वराय नमो नमः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु नमो नमः। तस्मया स्नापयामि तस्म जनकल्याणाय विश्वकल्याणाय समर्पितमस्तु। ओम श्रीलक्ष्मीसिंहाय नमो नमः। हरि ओम ओम त्र्यंबकं यजामहे।